दशमस्कन्धः अथ नवतितमोऽध्यायः 90th chapter. श्रीशुक उवाच सुखं स्वपुर्यां निवसन् द्वारकायां श्रियः पतिः सर्वसम्पत्समृद्धायां जुष्टायां वृष्टिपुङ्गवैः त्रेभिश्चोत्तमवेषाभिः नवयौवनकान्तिभिः कन्दुकादिभिर्हर्ण्येषु क्रीडन्ति विस्तटिद्युभिः नित्यं सङ्कुलमार्गायामदच्युद्भिर्मदङ्गजैः सलङ्कृतैर्भटैरश्वैरथैश्च कनकोज्ज्वलैः नित्यं सङ्कुलमार्गायामदच्युद्भिर्मदङ्गजैः स्वलङ्कृतैर्भटैरश्वैरथैश्च उद्यान उपवनाढ्याया पुष्पितद्रुमराजिषु निर्विशद्भृङ्गविहगैः नादितायां समन्ततः रेमे षोडशसाहस्रपत्नीनाम् एकवल्लभः तावद् विचित्ररूपोऽसौ तद्गृहेषु महर्दिषु प्रोत्फुल्लोत्पलकल्हारकुमुदाम्भोजरेणुभिः वासितामलतो येषु कूजद्विजकुलेषु च
विजहार विगाह्याम्बो हृदि नीषु महोदयः कुचकुङ्कुमलिप्ताङ्गः परिरब्धश्च योषिता उपगीयमानो गन्धर्वैः मृदङ्गपनवानकान् वादयद्भिर्मुदा वीणां सूतमागतवन्दिभिः शिच्यमानोच्युतस्ताभिः असन्ति विस्मरेचकैः प्रतिसिञ्चन् विचिक्रीडे यक्षेवर्यक्षराडिव ताक्लिन्न वस्त्रविवृतोरुकुचः प्रदेशाः सिञ्चन्त्य उद्धृतबृहत्कबरः प्रसूनाः कान्तं स्मरेचकजिहीरशयोपगुह्य जातस्मरोत्सवलसद्वदनाविरेजुः कृष्णस्तु तत्स्तनविषञ्चित कुङ्कुमस्रक् क्रीडाभिशङ्कदुतकुन्तलवृन्दबन्धः सिञ्चन्मुहुर्युवतिभिः प्रतिसिच्यमानो रेमे करेणुभिरिवेभ पतिः परीतः
ನಟಾನಾಂ ನರ್ತಕೀನಾಂ ಚ ಗೀತವಾದ್ಯೋಪಜೀವಿನಾಂ ಕ್ರೀಡಾಲಂಕಾರವಾಸಾಂಸಿ ಕೃಷ್ಣೋದಾತ್ತಸ್ಯ ಚ ಸ್ತ್ರಿಯಃ ಕೃಷ್ಣಸ್ಯೈವಂ ವಿಹರತೋ ಗತ್ಯಾಲಾಪೇಕ್ಷಿತಸ್ಮಿತೈಃ ನರ್ಮಶ್ವೇಲಿ ಪರಿಷ್ಪಂಗೈಃ ಸ್ತ್ರೀಣಾಂ ಕಿಲ ಹೃತಾ ಧಿಯಃ ಕೃಷ್ಣಸ್ಯೈವಂ ವಿಹರತೋ ಗತ್ಯಾಲಾಪೇಕ್ಷಿತಸ್ಮಿತೈಃ ನರ್ಮಶ್ವೇಲಿ ಪರಿಷ್ಪಂಗೈಃ ಸ್ತ್ರೀಣಾಂ ಕಿಲ ಹೃತಾ ಧಿಯಃ ऊचुर्मुकुन्दैकदियो गिर उन्मत्तवज्जडम् चिन्तयन्त्योरविन्दाक्षं तानि मे गततः शृणु महिष्य ऊचुः कुररिविलपसि त्वं वीतनिद्रा न शेषे स्वपिति जगति रात्र्यामीश्वरो गुप्तबोधः वयमिव सखि कच्चित् गाढनिर्भिन्न वेचेता नलिन नयनः सोदारलीलेक्षितेन नेत्रे निमीलयसि नक्तमदृष्टबन्धुः त्वं रोरवीषि करुणं बत चक्रवाकी दास्यं गता वयमिवाच्युतपादजुष्टाम् किं वा सजं स्पृहयसे कबरेण वोढुम्
किं वा स्वयं स्मरायसे कबरेण वोढुम् मेघयसि नक्तमनुस्रवन्धो त्वं रोरवीशिकरुणाम्बरचक्रवाकी दास्यं तदा वैद्यवाचिलवादनिष्ठा किं वा स्वयं स्पृहयसे कबरेण वोढुम् भोभो सदा निष्ठनसे उदन्वते अलब्ध निद्रोदिगतः प्रजागरः किं वा मुकुन्दापहृतात्मलाञ्छनः प्राप्तां दशां त्वं च गतो दुरत्ययाम् त्वं यक्ष्मणा बलवतासि गृहीत इन्दो क्षीणस्तमो न निजदीदिति विक्षिणोषि कच्चित् मुकुन्द गतितानि यथा वयं त्वम् विस्मृत्य भोस्तगितगीरुपलक्ष्य सेनः किन्त्वा सरितमस्माभिः मलयानि लते प्रियम् गोविन्दापाङ्गनिर्भिन्ने हृदि रयसि न स्वरम् मेघश्रीमन्त्वमसि दयितो यादवेन्द्रस्य नूनम् श्रीवत्साङ्कं वयमिव भवाद्यायति प्रेमबद्धः अत्युत्कण्ठः शबलहृदयोऽस्मद्विधो बाष्पदाधाः स्मृत्वा स्मृत्वा विसृजसि मुहुर्दुःखदस्तत्प्रसङ्गः श्रीमत्वमसि
श्रीवत्साङ्गमयमिव भवत्याय चित्रेण वक्तः अद्युत्कण्ठश्रवणर्गयो मल्लिको वाष्पदानः स्मृत्वा स्मृत्वा विसृजसि मुहुर्दुःखतस्तत्प्रसन्नाः प्रिय रावपदानि भाषसे मृत संजीवितया नया गिरा करवाणि किमद्यते प्रियं वद मे वल्गितकण्ठकोकिल करवाणि मध्यते प्रियं वदमेवल्गितकण्ठकोकिला प्रियरामपदानि भाषसे मृतसञ्जीवितया नया गिरा करवाणि मध्यते प्रियं वदमेवल्गितकण्ठकोकिला न चलसि न वदस्युदार बुद्धे क्षितिधर चिन्तयसे महान्तमर्थम् अपि बत वसुदेव नन्दनाङ्घ्रिं वयमिव कामयसे स्तनैर्विदर्तुम् अभिमत वसुदेव नन्दनाङ्घ्रिं वयमिव कामयसे स्तनैर्विदर्तुम् न चलसि न वदस्युदारबुद्धे क्षितिधर चिन्तयसे महान्तमर्थम् अभिमत वसुदेव नन्दनाङ्घ्रिं वयमिव कामयसे स्तनैर्विदर्तुम् शुष्यद्रदाकर्षिता बध सिन्धुपत्न्यः सम्प्रत्यपास्तकमलश्रिय इष्टभर्तुः यद्वद्वयं मधुपतेः प्रणयावलोकमप्राप्य मुष्टहृदया पुरुकर्षिता स्म हंसस्व हंसस्वागतमस्य तापि बपयो ब्रूह्यङ्गशौरे कथाम् दूतं त्वानुविदाम कच्चिदजितः स्वस्त्यास्त उक्तं पुरा किं वा नश्चल संहृद स्मरति तं कस्मात् भजामो वयम् चौद्रालापय कामदं श्रियमृते सैवैकनिष्ठा स्त्रियाम्
इतीदृशेन भावेन कृष्णे योगेश्वरेश्वरे क्रियमाणेन माधव्यो लोभिरे परमां गतिम् श्रीहरये नमः। देवनस्मरणं गोविन्दा